गरुड़ पुराण द्वितीय अध्याय। यमलोक की यातनाएं। यम मार्ग में पड़ने वाली 16 पुरियों में क्रमशः गमन, वैतरणी नदी का स्वरूप तथा प्रेत के निमित्त किए जाने वाले पिंडदान आदि का वर्णन। संस्कृत में। गरुड़वाच। कीदृशो यमलोकस्य पंथा भवति दुःखदः, तत्र यान्ति यथा पापास्तन्मे कथय केशव। श्री भगवान वाच। यममार्गं महद्दुःखप्रदं ते कथयाम्यहं, मम भक्तोऽपि तच्छ्रुत्वा त्वं भविष्यसि कंपितः। वृक्षच्छाया न तत्रास्ति यत्र विश्रमते नरः, यस्मिन् मार्गेण चान्नाघं येन प्राणान् समुद्धरे। न जलानि दृश्यन्ते क्वापि तृषितोऽतीव यः पिबेत्, तप्यन्ते द्वादशादित्याः प्रलयान्ते तथा खगः। तस्मिन् गच्छति पापात्मा शीतवातेन पीडितः, कण्टकैर्विद्यते क्वापि क्वचित् सर्पैर्महाविषैः, सिंहैर्व्याघ्रैः श्वभिर्मोघैर्भक्ष्यते क्वापि पापकृत्, वृश्चिकैर्दश्यते क्वापि क्वचिद्याति वाह्निना। ततः क्वचिन्महाघोरमसिपत्रवनं महत्, योजनानां सहस्रे द्वे विस्तारायामतः स्मृतं। काकोलूकवटगृधसरधादं संकुलं, सदा वाग्मी च तत्पत्रैश्छिन्नभिन्नः प्रजायते। क्वचित् पतत्यन्धकूपे विकटात् पर्वतात्, क्वचित् गच्छते क्षुरधारासु शङ्कूनामुपरि, क्वचित् स्खलत्यन्धे तमस्त्युग्रे जले निपतति, क्वचित् पङ्कजलौकाढ्ये, क्वचित् सन्तप्तकर्दमे सन्तप्तबालुकाकीर्णे मातताम्रमये, क्वचित् तङ्गारराशौ च महाधूमाकुले, क्वचित् तङ्गारवृष्टिश्च शिलावृष्टिः सवज्रका, रक्तवृष्टिः शस्त्रवृष्टिः, क्वचिदुष्णाम्बुवर्षणं क्षारकर्दमवृष्टिश्च महानिम्नानि च, क्वचित् वप्रप्ररोहणं क्वापि कन्दरेषु प्रवेशनं। गाढान्धकारस्तत्रास्ति दुःखारोहशिला, क्वचित् पूयशोणितपूर्णाश्च विष्ठापूर्णहृदा, क्वचित् मार्गमध्ये वहत्युग्रा घोरा वैतरणी नदी, सा दृष्ट्वा दुःखदा किन्वा यस्या वार्ता भयावहा। शतयोजन विस्तीर्णा पूयशोणितवाहिनी, अस्थिवृन्दतटा दुर्गा मांसशोणितकर्दमा, अगाधा दुस्तरा पापैकेशशैवालदुर्गमा, महाग्राहसमाकीर्णा घोरपक्षिशतैर्वृता। आगतं पापिनं दृष्ट्वा ज्वालाधूमसमाकुला, क्वथ्यते सा नदी तार्क्ष्यकटाहान्तर्घृतं यथा। कृमिभिः सङ्कुला घोरैः शुचिवक्त्रैः समन्ततः, वज्रतुण्डैर्महागृध्रैर्वायसैः परिवारिता, शिशुमारैश्च मकरैर्जलौकामत्स्य कच्छपैः, अन्यैर्जलस्थैर्जीवैश्च पूरिता मांसभेदकैः। पतितास्तत्प्रवाहे च क्रन्दन्ति बहुपापिनः, हा भ्रातः पुत्र तातेति प्रलयन्ति मुहुर्मुहुः। क्षुधितास्त्रिषिताः पापा पिबन्ति किल शोणितं, सा सारिद्रुधिरापूरं वहन्ति फेनिलं बहु। महाघोराति गर्जन्ति दुर्निरीक्षा भयावहा, तस्या दर्शनमात्रेण पापा स्युर्गचेतना। बहुवृश्चिक संकीर्णा सेविता कृष्णपन्नगैः, तन्मध्ये पतितानां च त्राता कोऽपि न विद्यते। आवर्त शतसाहस्रैः पाताले यान्ति पापिनः,
क्षणं तिष्ठन्ति पाताले क्षणादु परिवर्तने वर्तिनः पापिनां पतनायैव निर्मिता सा नदी खग न पारं दृश्यते तस्या दुस्तरा बहु दुःखदा एवं बहुविधक्लेशे यममार्गेति दुःखदे न क्रोशन्तश्च रुदन्तश्च दुःखिता यान्ति पापिनः पाशेन यन्त्रिताः केचित् कृष्यमाणास्तथाङ्कुशैः शस्त्राग्रैः पृष्ठतः प्रोतैर्नीयमानाश्च पापिनः नासाग्रपाशकृष्ठाश्च कर्णपाशैस्तथा परे कालपाशैः कृष्यमाणा काकैः कृष्यास्तथा परे ग्रीवा बाहुषु पादेषु बद्धा पृष्ठे च शृङ्खलैः अयोभारचयं केचिद् वहन्तः पथि यान्ति ते यमदूतैर्महाघोरैस्ताड्यमानाश्च मुद्गरैः वमन्तो रुधिरं वक्त्रा तदेवाश्नन्ति ते पुनः शोचन्तः स्वानि कर्माणि ग्लानिं गच्छन्ति जन्तवः अतीव दुःखसम्पन्ना प्रयान्ति यममन्दिरम् यथा धेनुसहस्रेषु वत्सो विन्दति मातरं तथा पूर्वकृतं कर्म कर्तारमनुगच्छति महता पुण्ययोगेन मानुषं जन्म लभ्यते तत्प्राप्य न कृता धर्मः कीदृशं हि मया कृतं मया न दत्तं न हुतं हुताशने तपो न तप्तं त्रिदशा न पूजिता न तीर्थसेवा विहिता विधानतो देहिन् क्वचिन्निस्तरयत्वया कृतं न पूजिता विप्रगणा सुरापगा न चाश्रिता सत्पुरुषा न सेविता परोपकारो न कृतः कदाचन देहिन् क्वचिन्निस्तरयत्वया कृतं जलाशयो नैव कृतो हि निर्जले मनुष्यहेतो पशुपक्षिहेतवे गोविप्रवृत्त्यर्थमकारी नान्वपि देहिन् क्वचिन्निस्तरयत्वया कृतं न नित्यदानं न गवाहिर्निकं कृतं न वेदशास्त्रार्थवचः प्रमाणितं श्रुतं पुराणं न च पूजितोऽज्ञो देहिन् क्वचिन्निस्तरयत्वया कृतं न ज्ञानमार्गो न च योगमार्गो न कर्ममार्गो न च भक्तिमार्गः न साधुसङ्गात् किमपि श्रुतं मया शरीरे निस्तरयत्वया कृतम् मानुष्यं लभ्यते कस्मादिति ब्रूते प्रसर्पति महता पुण्ययोगेन मानुषं जन्म लभ्यते न तत्प्राप्य प्रदत्तं हि याचकेभ्यः स्वकं धनं पराधीनं तद्भवदिति ब्रूते सगद्गदः सुखस्य दुःखस्य न कोऽपि तद्दाता परो ददातीति कुबुद्धिरेषा पुरा कृतं कर्म सदैव भुज्यते देहिन् क्वचिन्निस्तरयत्वया कृतम् एवं विलप्य बहुशो संस्मरन् पूर्वदैहिकं मानुषत्वं मम कुत इतक्रोशन् प्रसर्पति दशसप्तदिनान्येको वायुवेगेन गच्छति अष्टादशे दिने तार्क्ष्य प्रेतः सौम्यपुरं व्रजे तस्मिन् पुरवरे रम्ये प्रेतानां च गणो महान् पुष्पभद्रा नदी तत्र न्यग्रोधः प्रियदर्शन पुरे तत्र स विश्रामं प्राप्यते यमकिङ्करैः दारपुत्रादिकं सौख्यं स्मरते तत्र दुःखितः धनानि वृत्यपौत्राणि सर्वं शोचति वै यदा तदा प्रेतास्तु तत्रत्या किङ्कराश्चेदमब्रुवन् क्व धनं क्व सुतो जाया क्व सुहृत् क्व च बान्धवा स्वकर्मोपार्जितं भोक्ता मूढया हि चिरं पथि जानासि संबलाबलं बलमध्वगानां नो संबलाय यतसे परलोकपान्थ गन्तव्यमस्ति तव निश्चितमेव तेन मार्गेण यत्र न भक्तः क्रयविक्रयौ आबालख्यातमार्गोऽयं नैव मर्त्य श्रुतस्त्वया
पुराणसम्भवं वाक्यं किं द्विजेभ्योऽपि न श्रुतम् एवमुक्तस्ततो दूतैस्ताड्यमानश्च उद्गरै निपतन्नुत्पन्न धावन् पाशैराकृष्य ते बलात् अत्र दत्तं सुतै पौत्रै स्नेहाद्वा कृपयाथवा मासिकं पिण्डमश्नाति ततः सैरिपुरं व्रजेत् तत्र नाम नास्ति राजा वै जङ्गमः कालरूपधृक् तद्दृष्ट्वा भयभीतोऽसि विश्रामे कुरुते मतिम् उदकं चान्न संयुक्तं भुङ्क्ते तत्र पुरे गतः त्रैपाक्षिके वै यद्यत्तं स तत् पुरमतिक्रमेत् ततो नगेन्द्रभवनं प्रेतो याति त्वरान्वितः वनानि तत्र रौद्राणि दृष्ट्वा क्रन्दति दुःखितः निर्घृणै कृष्यमाणस्तु रुदते च पुनः पुनः मासत्रयावसाने तु तत्पुरं यथितो व्रजेत् भुक्त्वा पिण्डं जलं वस्त्रं दत्तं यत् बान्धवैरिह कृष्यमाण पुनः पाशैर्नीयतेऽग्रे च किङ्करै मासे तृतीये सम्प्राप्ते प्राप्य गन्धर्वपत्तनं तृतीयमासिकं पिण्डं तत्र भुक्त्या प्रसर्पति शैरागमं चतुर्थे च मासि प्राप्नोति वैपुरं पाषाणास्तत्र वर्षन्ति प्रेतस्योपरि भूरिशः चतुर्थमासिकं पिण्डं भुक्त्वा किञ्चित् सुखी भवेत् ततो याति पुरं प्रेतः क्रौञ्चं मासेऽथ पञ्चमे हस्तदत्तं तदा भुङ्क्ते प्रेतः कौञ्चपुरे स्थितः यत्पञ्चमासिकं पिण्डं भुक्त्वा क्रूरपुरं व्रजेत् सार्धकै पञ्चभिर्मासैर्न्यून षाण्मासिकं व्रजेत् तत्र दत्तेन पिण्डेन घटेनाप्यायतः स्थितः मुहूर्तार्धं तु विश्रम्य कम्पमानः स दुःखितः तत्पुरं तु परित्यज्य तर्जितो यमकिङ्करैः प्रयाति चित्रभवनं विचित्रो नाम पार्थिवः यमस्यैवानुवो भ्राता यत्र राज्यं प्रशास्तिः तं विलोक्य महाकायं यदा भीतः पलायते तदा सम्मुखमागत्य कैवर्ता इदमब्रुवन् वयं ते तर्तुकामाय महावैतरणीं नदीं नावमादाय सम्प्राप्ता यदि ते पुण्यमीदृशम् दानं वितरणं प्रोक्तं मुनिभिस्तत्त्वदर्शिभिः इयं सा तीर्यते यस्मात् तस्मात् वैतरणीं स्मृता यदि त्वया प्रदत्ता गौस्तदा निरुपसर्पति नान्यथेति वचस्तेषां श्रुत्वा हादैव भाषते तं दृष्ट्वा क्वथते सा तु तां दृष्ट्वा सोऽति क्रन्दते अदत्तदान पापात्मा तस्यामेव निमज्जति तन्मुखे कण्टकं दत्त्वा दूतैराकाशसंस्थितैः पडिशेन यथा मत्स्यस्तथा पारं प्रणीयते षाण्मासिकं च यत् पिण्डं तत्र भुक्त्वा प्रसर्पति मार्गे स विलपं याति बुभुक्षा पीडितो ह्यलं सप्तमे मासि सम्प्राप्ते पुरं भवापदं व्रजेत् तत्र भुङ्क्ते प्रदत्तं तत् सप्तमे मासि पुत्रकैः तत्पुरं तु व्यतिक्रम्य दुःखदं पुरमृच्छति महत् दुःखमवाप्नोति खे गच्छन् खेचरेश्वर मासे अष्टमे प्रदत्तं यत्पिण्डं भुक्त्वा प्रसर्पति नवमे मासि सम्पूर्णे नानाक्रन्दपुरं व्रजे नानाक्रन्दगणान् दृष्ट्वा क्रन्दमानान् सुदारुणान् स्वयं च शून्यहृदयः समाक्रन्दति दुःखितः विहाय तत्पुरं प्रेतस्तर्जितो यमकिङ्करैः सुतप्तभवनं गच्छेद्यशमे मासि कृच्छ्रतः पिण्डदानं जलं तत्र भुक्त्वापि न सुखी भवेत् मासि चैकादशे पूर्णे पुरं रौद्रं स गच्छति दशैकमासिकं तत्र भुङ्क्ते दत्तं सुतादिभिः
सार्धे चैकादशे मासि पयोवर्षणमृच्छति मेघास्तत्र प्रवर्षन्ति प्रेतानां दुःखदायका न्यूनातिकं च यच्छ्राद्धं तत्र भुङ्क्ते स दुःखितः सम्पूर्णे तु ततो वर्षे शीताढ्यन्नगरं व्रजेत् हिमाच्छत्तगुणं तत्र महाशीतं तपत्यपि शीतार्तक्षुदितः सोऽपि वीक्षते हि दिशो दश तिष्ठते बान्धवः कोऽपि यो मे दुःखं व्यपोहति किङ्करास्ते वदन्त्यत्र क्व ते पुण्यं हि तादृशम् उक्त्वा च वार्षिकं पिण्डं धैर्यमालम्बते पुनः ततः संवत्सरस्यान्ते प्रत्यासन्नेयमालये बहुभीतिपुरे गत्वा हस्तमात्रं समुत्सृजेत् अङ्गुष्ठमात्रो वायुश्च कर्मभोगाय खेचर यातना देहमासाद्य स याम्यै प्रयाति च और हृदयहितदानानि येन दत्तानि काश्यप अतिकष्टेन ते पुरं यान्ति गृहीत्वा कर्मबन्धने धर्मराजपुरे सन्ति चतुर्द्वाराणि केचर यत्रायं दक्षिणद्वारमार्गस्थे परिकीर्तितः अस्मिन् पथि महाघोरे श्रमपीडिता यथा यं तथा प्रोक्तं किं भूयः श्रोतुमिच्छसि।